ऋणमुक्तीचे मंगळाचे स्तोत्र ऋणमोचक मंगल स्तोत्रम श्री गणेशाय नमः। मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः पूजो भौमो भूतिदो भुविनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्तापहर्ता च सर्व काम फलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्तैतत् पठनीयं शतानुभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारको महाभाग भगवान भक्तवत्सलः त्वां नमामि ममाशेषं ऋणवाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापः नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शुक्रविष्णुना मनुष्याणां तुका कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रां देहि धनं देहि त्वामसि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः। एभिर्द्वादशीभिः श्लोके यः स्तौति च धरासुतं महतीं श्रियमाप्नोति यः परो धनदो युवा। इति श्री स्कंदपुराणे भार्गवप्रोक्तं ऋणमोचक मंगलस्तोत्रं सम्पूर्णम्।